श्रीगुरुभ्यो नमः। हरिः ओम्। अग्नाविष्णो महितद्वां महित्वं वीतं घृतस्य गुह्यानि नाम दमे सप्तरत्नादधाना प्रतिमाञ्जिह्वा घृतमाचरण्ये। अग्नाविष्णो महिधाम प्रियं वां वीथो घृतस्य गुह्याजुषाणा दमे दुष्टुतीर्वा वृधाना प्रतिमाञ्जिह्वा घृतमुच्चरण्ये। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती नाम वित्रियवतु। आनो दिवो बृहतः पर्वतादा सरस्वती यजता गन्तु यज्ञम्। अवन् देवी जुजुषाणा घृताजी शक्मान्नो वाजमुषति शृणोतु। बृहस्पते जुषस्वनो हव्यानि विश्वदेव्या स्वरत्नानि दाशुषे। देवा पित्रे विश्वदेवाय वृष्णे यज्ञैर्विधेम नमसा हविर्भिः। बृहस्पते सुप्रजा वीरवन्दो वयज्ञस्यामपतयोरयीणा। बृहस्पते अतियधर्यो अर्हाद्युमद्विभाति क्रतुमज्जनेषु। यद्वेदयच्छवसर्त प्रजा तदस्मासूत्रविणन्धे चित्र। आनो मित्रावरुणा घृतैर्गव्यूतिमुक्षतम्। मध्वारजागोऽसिदुक्रतु। प्रवाहवासि श्रुतं जीवसेन आनो गव्यूतिमुक्षतं घृतेन। आनो जने श्रवयतं युवाना श्रुतं मे मित्रावरुणा हवेमा। अग्निं वः पूर्व्यङ्गिरा देवमीडे वसूनाम्। पर्यन्तः पुरुप्रियं मित्रं नक्षेत्रसाधसम्। मक्षू देववतो रथः शूरो वा पृत्सुकासुचित्। देवानाय इन्मनो यजमान इयक्षत्यभीदयज्वनो भुवत्। न यजमानरिष्यसि न सुन्वान न देवयो। तत्र सुवीर्यमुदत्यदाश्वश्वियम्। न किष्टं कर्मणा न शन्न प्रयोषन्न योषति। उपक्षरं विसिन्धवो मयो भुव ईजानं च यक्ष्यमाणं च धेनवः। पृणन्तं च पपुरिं च श्रवस्य वो घृतस्य धारा उपयन्ति विश्वतः। सोमारुद्रापि बृहतं विषुजीममी वायानो गयमा विवेश। हारे बाधेथान्निर्वृतिं पराजैः कृतञ्चिदेनः प्रमुक्तमस्मत्। सोमारुद्रायुपमेतान्यस्मे विश्वातनूषु भेजयानि धत्तम्। अवस्यतं मुञ्चतं यन्नो अस्ति तनूषु बद्धं कृतमेनो अस्मत्। सोमापूषणा जननारयीणाञ्जनना दिवो जनना पृथिव्याः। जातौ विश्वस्य भुवनस्य गोपौ देवा अकृण्वन्नमृतस्य नाभिम्। इमौ देवौ जायमानौ जुषं देवौ तमागोऽसि गोहतामजुष्टाभ्यामिन्द्रः पक्वमास्वन्तः सोमापूषभ्याञ्जनदुःश्रियासु। सम्प्रत्नवन्निकाव्येन्द्रं वो विश्वतः नरः। सोम विश्वतो रक्षा राजन्नघायतः। नरिष्ये त्वावतः सखा। याते धामानि दिव्या पृथिव्यां या पर्वतेष्वोषधीष्मप्सु। देभिर्नो विश्वैः सुमना अहेडन् राजन् सोमप्रतिहव्या गृभाय। मीषो मासवेदसा सहूतीवनतङ्गिरः। सन्देवत्रा बभूवधुः। युवमेतानि दिविरोचनान्यग्नि
अग्निश्च सोमसक्रतू अधत्तम् युवगो सिन्धुगोरभिशस्तेरभद्यादग्नीशो भावमुञ्चतम् गृभीतान् अग्नीशो मा विमगो सुमे शृणुतम् वृषणाहम् प्रतिसूक्तानि हर्यतम् भवतम् दासुषे मयः आम्यम् विवो मातरिष्वाय भारामथ्रादन्यम् वरिष्येनो अत्रे अग्नीशो वा ब्रह्मणा वा वृधानोरुञ्यज्ञाय चक्रथुर्लोकम् अग्नीशो मा हविषः प्रस्थितस्य वीतगो हर्यतम् वृषणायुषेथा सुशर्माणा स्ववसाहि भूतमथा धत्तं यजमानाय शय्योः आप्यायस्व संवे गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पद आनः शृण्वन्नोतिभिः सीदसादनम् इञ्जनेन सविशा स जन्मना स पुत्रैर्वाजम् भरते धनाद्रुभिः देवानान्यः पितरमाविवासति श्रद्धामनाहविषा ब्रह्मणस्पतिम् सुष्टुभास अर्क्वता गणेन बलगोरुरोजफलिगगोरवेण बृहस्पतिरुस्त्रिया हव्यसोदः कनिक्रदत्वा वशतीरुदाजत् मरुतो यद्धवो दिवो यावः शर्मा यमायाति वृषभस्तु विष्मान् दाता वसूनाम् पुरुहूतो अर्हन् सहस्राक्षो गोत्रभिद्वज्रबाहुरस्मासु देवो द्रविणम् दधातु येतेर्यमन् बहवो देवयानाः पन्थानो राजन्विव आचरन्ति तेभिर्नो देवमहिषर्म यच्छन्न एधि द्विपदेशम् चतुष्पदे क्रमङ्गिरोभिर्गृणानो विपर्वतस्य दृगोहितान्यैरते रुद्रोधागुंसि कृत्रिमाण्येषा गो सोमस्य तामद इन्द्रश्चकार रुद्रादग्रेण विमिमायमानैर्वज्रेण खान्यतृणन्नदीना सृजत्पथिभिर्दीर्घयाथैः सोमस्य तामद इन्द्रश्चकार प्रयोजज्ञे विद्वागो अस्य बन्धुम् विश्वानि देवो जनिमा विभक्ति ब्रह्मण उज्जभारमध्यान्नीचादुच्चा स्वधयाभिप्रतस्थौ महान्मही अस्तभायद्विजातोऽत्यागो सत्मपार्थिवञ्जरजः बुद्धादाष्टजनुषाभ्यग्रम् बृहस्पतिर्देवता यस्य सम्राट् यो अक्रमभ्यर्त्योजसा बृहस्पतिमा विवासन्ति देवाः बलम् विपुरो दर्दरीति अनिक्रदत्सुवरपोजिगाय जाता ओषधयो देवेभ्यः स्त्रियुगम् पुरा अन्नामि बभ्रूणामहगोशतम् धामानि सप्त च शतम् वो अम्बधामानि सहस्रमुत वोरुहः राजदक्रत्वो यूयमिमम् मे अगदम् कृता पुष्पावतीः प्रसूवतीः फलिनीरफला उताश्वा इव सजित्वरीर्भिरुधः पारयिष्णवः ओषधीरिति मातरस्तद्वो देवीरुपब्रुवे भागोऽसि विघ्नतीरितरपश्चादयमानाः अश्वत्थेवो निषदनम् पर्णेवो वसतिः कृता भाग इत्यि
विलासथयत्सनवथ पूरुषा यदहं वाजयन्निमा ओषधीर्हस्त आदधे आत्मा यक्ष्मस्य नश्यति पुराजीवगृभो यथा यदोषधयः सङ्गच्छन्ते राजानः समिता विवा विप्रः स उच्यते भिषक्रक्षोहामीव चादनः निष्कृतिर्नाम वो माताथा यूयज्ञस्थसङ्कृतिः पदत्रिणी स्थनयदामयति निष्कृता अन्यावो अन्यामवत्वन्यान्यस्या उपावता सर्वा ओषधयः संविधाना इदं मे प्रावतावचः पुष्पा ओषधीनां गावो गोष्ठादिवेरते नगोसनिष्यन्दीनामात्मानन्दवपूरुषा विश्वाः परिष्ठाः सेन इव व्रजमक्रमुः ओषधयः प्राचुच्य मुर्यत्किञ्च तनुवागोरपः यास्त आतस्थुरात्मानय्या आविविशुः परुः परुः नास्ते यक्ष्मं विबाधन्नामुक्रो मध्यमशीरिवा यक्ष्मप्रपदश्येनेन गिरिदेविना साकं वातस्य त्राज्या साकन्नश्च निहागया अश्वावती गोसोमवती मूर्जयन्ती मुदोजसम् आमित्सि सर्वा ओषधीरस्मा अरिष्टदातये याः फलिनीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पति प्रसूतास्तानो मुञ्जन्मगोहसः या ओषधयः सोमराज्ञीः प्रविष्टाः पृथिवीमनो तासान्ममस्युत्तमा प्रणो जीवातवे सुवा अपतन्तीरवदन्ति व ओषधयः यङ्गेवमश्च वामहेन सरिष्याति पूरुषः याश्चेदमुपशृण्वन्ति याश्च दूरं परागताः सङ्गत्यताः सर्वा अस्मै सन्दत्तभेषजम् मा गोरिषत्खनिता यस्मै चाहं खनामि वः विपत्यदुष्पदस्माकगो सर्वमस्मनातुर ओषधयः संवदन्ते सोमेन सह राज्ञा यस्मै करोति ब्राह्मणस्तगो राजन्वारयामसि जनोनश्च जनः सर्ववीरागो सर्ववीरान्नश्च जनः सर्ववीरान् नः सर्ववीरागो सर्ववीरान्नो नः सर्ववीरान्निनि सर्ववीरान्नो नः सर्ववीरान्नि सर्ववीरान्निनि सर्ववीरागो सर्ववीरान्नि यच्छतु यच्छतु नि सर्ववीरागो सर्ववीरान्नि यच्छतु सर्ववीरामिति सर्वा वीरा नियच्छतु यच्छतु नियच्छतु यच्छत्विति यच्छतु अग्ने अच्छाच्छाग्ने ग्ने अच्छावद वदाच्छाग्ने ग्ने अच्छावद अच्छावद वदाच्छाच्छावदेह वदाच्छाच्छावदेह वदेह वदवदेह नो न इह वदवदेह नः इह नो न इहेह नः प्रति प्रति न इहेह नः प्रति नः प्रति प्रति नो नः प्रति नो नः प्रति नो नः प्रति नः प्रति नो नः प्रति प्रति नः सुमना सुमना नः प्रति प्रति नः सुमना नः सुमना सुमना नो नः सुमना भव भव सुमना नो नः सुमना भव सुमना भव भव सुमना सुमना भव सुमना इति सुमनाः
यच्छ यच्छ नो नो यच्छ भुवो भुवो यच्छ नो नो यच्छ भुवः यच्छ भुवो भुवो यच्छ यच्छ भुवस्पते पते भुवो यच्छ यच्छ भुवस्पते भुवस्पते पते भुवो भुवस्पते धनदा धनदा स्पते भुवो भुवस्पते धनदा पते धनदा धनदा स्पते पते धनदा अस्यति धनदा स्पते पते धनदा अति धनदा अस्यति धनदा धनदा असिनो नोऽसि धनदा धनदा असिनः धनदा इति धनदाः असिनो नोऽस्यति नस्त्वन्मन्नोऽस्यति नस्त्वम् नस्त्वन्मन्नो नस्त्वम् त्वमिति त्वम् प्रणो नः प्रप्रणो यच्छतु यच्छतु नः प्रप्रणो यच्छतु नो यच्छतु यच्छतु नो नो यच्छत्वर्यमा यच्छतु नो नो यच्छत्वर्यमा यच्छत्वर्यमा यच्छतु यच्छत्वर्यमा प्रप्रार्यमा यच्छतु यच्छत्वर्यमा अर्यमा प्रप्रार्यमार्यमा प्रभगो भगः प्रार्यमार्यमा प्रभगः प्रभगो भगः प्रप्रभगः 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 भगः प्रप्रभगो भगः प्रबृहस्पतिर्बृहस्पतिः प्रभगो भगः प्रबृहस्पतिः प्रबृहस्पतिर्बृहस्पतिः प्रप्रबृहस्पतिः बृहस्पतिरिति बृहस्पतिः प्रदेवा देवाः प्रप्रदेवाः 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 देवाः प्रप्रदेवा देवाः प्रोतोत प्रदेवा देवाः प्रोता प्रोतोत प्रप्रोत सूनृता सूनृतोत प्रप्रोत सूनृता उत सूनृता सूनृतोतोत सूनृता प्रप्रसूनृतोतोत सूनृता सूनृता प्रप्रसूनृता सूनृता प्रवाग्वाग् प्रसूनृता सूनृता प्रवाग्वाग् प्रप्रवाग् देवी देवी वाग् प्रप्रवाग् देवी वाग् देवी देवी वाग् वाग् देवी ददातु ददातु देवी वाग् वाग् देवी ददातु देवी ददातु ददातु देवी देवी ददातु नो नो ददातु देवी देवी ददातु नः ददातु नो नो ददातु ददातु नः न इति नः अर्यमणं बृहस्पतिं बृहस्पतिमर्यमणमर्यमणं बृहस्पतिमिन्द्रमिन्द्रं बृहस्पतिमर्यमणमर्यमणं बृहस्पतिमिन्द्रम् बृहस्पतिमिन्द्रमिन्द्रं बृहस्पतिं बृहस्पतिमिन्द्रं दानाय दानायेन्द्रं बृहस्पतिं बृहस्पतिमिन्द्रं दानाय इन्द्रं दानाय दानायेन्द्रमिन्द्रं दानाय चोदय चोदय दानायेन्द्रमिन्द्रं दानाय चोदय दानाय चोदय चोदय दानाय दानाय चोदय चोदयेति चोदय वाचं विष्णुं विष्णुं वाचं वाचं विष्णुगो सरस्वती गो सरस्वतीं विष्णुं वाचं वाचं विष्णुगो सरस्वतीं विष्णुगो सरस्वती गो सरस्वतीं विष्णुं विष्णुगो सरस्वती गो सभितार गो सरस्वतीं विष्णुं विष्णुगो सरस्वती गो सभितारम् सरस्वती गो सभितार
रगो सरस्वती गो सरस्वती गो सभितारञ्जज सभिता रगो सरस्वती गो सरस्वती गो सभितारञ्ज सभितारञ्जज सभितारगो सभितारञ्ज भागिनं भागिरञ्ज सभितारगो सभितारञ्ज भागिनं भागिनं भागिरञ्ज भागिनं भागिनमिति भागिनं सो भगो राजा नगो सो भगो राजा वरुणं वरुणगो राजा नगो सो भगो राजानं वरुणं वरुणगो राजानं वरुणभग्निं वरुणगो राजानं वरुणभग्निं वरुणभग्निमन्वारभामहे अन्वारभामहे अग्निं वरुणभग्निमन्वारभामहे अग्निमन्वारभामहे अन्वारभामहे अग्निभग्निमन्वारभामहे अन्वारभामः इत्यनु आरभामहे देवीं वाचमजनयन्त देवाः तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेशवोर्जन्दुहाना धेनुर्वागस्मानुपदुष्टुदयितु यद्वाग्वदन्यविजेतनानि राष्ट्री देवानान्निषसादमन्द्रा चतस्र ऊर्जन्दुहेपयागुंसि क्वस्मिनस्याः परमञ्जगाम गौरीमिमाय सलिलानितक्षति एकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्राक्षरा परमे व्योमन् तस्यागो समुद्राधिविक्षरन्ति तेन जीवन्ति प्रतिशश्चतस्रः ततः क्षरत्यक्षरम् तद्विश्वमुपजीवति श्री गुरुभ्यो नमः हरि ओम अम्बे अम्बिके बालिके नमानायति कश्चन सस्त्यशवकाः सुभद्रिका श्रीश्च ते लक्ष्मीश्च पत्न्या रात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् ईशान्येखाणामुम् एखाण सर्वलोकम् एखाण भावकाराः सरस्वती भाजेभिर्भाजिनीवती यज्ञं पष्टु धिया वसुपयामगृहीतोऽसि सावित्रोऽसि च नो धाश्च नो धासि च नो मयि धेहि जिन्वजज्ञपतिं भगाय देवाय त्वा सवित्रे ॐ परित्य भूतानि भूतानि परित्य भूतानि परित्य भूतानि परित्य भूतानि परित्य
भूतानि भूतानि परीत्य लोकान् लोकान् परीत्य भूतानि भूतानि परीत्य लोकान् परीत्य लोकान् लोकान् परीत्य परीत्य लोकान् परीत्य परीत्य लोकान् परीत्य परीत्य लोकान् परीत्य परीत्येति परीत्य लोकान् परीत्य परीत्य लोकान् लोकान् परीत्य सर्वाः सर्वाः परीत्य लोकान् लोकान् परीत्य सर्वाः परीत्य सर्वाः सर्वाः परीत्य परीत्य सर्वाः प्रदिशाः प्रदिशाः सर्वाः परीत्य परीत्य सर्वाः प्रदिशाः परीत्येति परीत्य सर्वाः प्रदिशाः प्रदिशाः सर्वाः सर्वाः प्रदिशो दिशो दिशाः प्रदिशाः सर्वाः सर्वाः प्रदिशो दिशाः प्रदिशो दिशो दिशाः प्रदिशाः प्रदिशो दिशश्च च दिशाः प्रदिशाः प्रदिशो दिशश्च प्रदिश इति प्रदिशाः दिशश्च च दिशो दिशश्च चेति च उपस्थाय प्रथमजां प्रथमजामुपस्थायोपस्थाय प्रथमजा रेतस्य रेतस्य प्रथमजामुपस्थायोपस्थाय प्रथमजा रेतस्य उपस्थायेत्युपस्थाय प्रथमजामृतस्य रेतस्य प्रथमजां प्रथमजामृतस्यात्मनात्मन रेतस्य प्रथमजां प्रथमजामृतस्यात्मना प्रथमजामिति प्रथमजाम् रेतस्यात्मनात्मन रेतस्य रेतस्यात्मनात्मानमात्मन रेतस्य रेतस्यात्मनात्मानम् समभ्यात्मानमात्मानमभिसग्गो अभिसग्गो समभ्यभिसंविवेश विवेश समभ्य
संविवेश संविवेश विवेश सद्गो संविवेश विवेशेति विवेश परिद्या वा पृथिवी द्या वा पृथिवी परिद्या वा पृथिवी सद्याः सद्योद्या वा पृथिवी परिद्या वा पृथिवी सद्याः द्या वा पृथिवी सद्याः सद्योद्या वा पृथिवी द्या वा पृथिवी सद्य इति वेत्वा सद्योद्या वा पृथिवी द्या वा पृथिवी सद्य इति वा द्या वा पृथिवी इति द्या वा पृथिवी सद्य इति वेत्वा सद्याः सद्य इति वा परित्वा सद्याः सद्य इति वा हित्वा परित्वेत्वा परिलोकान् परित्वेत्वा परिलोकान् दिशो दिशाः परिलोकान् लोकान् परिदिशाः परिदिशो दिशाः परिदिशाः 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 दिशाः परिदिशो दिशाः परिस्वाहा स्वाहा परिदिशो दिशाः परिस्वाहा स्वाहा परिस्वाहा स्वरिति स्वाहा पावकानः सरस्वती तन्तुमृतस्य रेतस्य तान्तुमृतस्य रेतस्य विततामिति वितताम् विधृत्य तद्विधृत्य विधृत्य तदापश्यत तद्विधृत्य विधृत्य तदापश्यत विधृत्येति विधृत्य तदापश्यत
वाति बाजेभिर्बाजिनीवति यज्ञं वष्टो ध्येया वसुः तदरिना तदराना ना रे వీణవాయించెనే అలమేలు మంగమ్మ వేణుగాన విలోలుడైన వెంకటేశునోదా వీణవాయించెనే అలమేలు మంగమ్మ వీణవాయించెనే అలమేలు మంగమ్మ వేణుగాన విలోలుడైన వెంకటేశునోదా వీణవాయించెనే అలమేలు మంగమ్మ వేణుగాన విలోలుడైన వెంకటేశునోదా వీణవాయించెనే అలమేలు మంగమ్మ కురులు మెల్లన జారగా సన్నజాజి బిరులు జల్లన రాలగా కురులు మెల్లన జారగా సన్నజాజి బిరులు జల్లన రాలగా కర కంకణంబులు గల్లని మ్రోయగా కర కంకణంబులు గల్లని మ్రోయగా మరువైన వజ్రాల మెరుగుతులాడగా కర కంకణంబులు గల్లని మ్రోయగా మరువైన వజ్రాల మెరుగుతులాడగా వీణవాయించెనే అలమేలు మంగమ్మ వేణుగాన విలోలుడైన వెంకటేశునోదా వీణవాయించెనే అలమేలు మంగమ్మ సందిటి దండలు కదలగాను ఆని ముత్యాల సరులు ఉయ్యాలలుగగాను సందిటి దండలు కదలగాను ఆని ముత్యాల సరులు ఉయ్యాలలుగగాను అందమై పాలిండ్లను అలదిన కుంకుమ అందమై పాలిండ్లను అలదిన కుంకుమ గంధము చెమటచే కరగి గుమగుమ మనగా అందమై పాలిండ్లను అలదిన కుంకుమ గంధము చెమటచే కరగి గుమగుమ మనగా వీణవాయించెనే
వాయించనే అలమేలు మంగమ్మ వేణుగాన విలోలుడైన వెంకటేశునోద వీణ వాయించనే అలమేలు మంగమ్మ ఘననయనములు మెరయగా వింతరాగములు ముద్దులు పులుకగా ఘననయనములు మెరయగా వింతరాగములు ముద్దులు పులుకగా గణని భవేణి యంత్రగాత్రము మేరయగా పగ పద పద నిర భగ పదని సా పదని దని సా సా పగ పద గణని భవేణి యంత్రగాత్రము మేరయగా వినడి శ్రీ వెంకటేశుల వీణుల బిందుగా గణని భవేణి యంత్రగాత్రము మేరయగా వినడి శ్రీ వెంకటేశుల వీణుల బిందుగా వీణ వాయించనే అలమేలు మంగమ్మ వేణుగాన విలోలుడైన వెంకటేశునోద వీణ వాయించనే అలమేలు మంగమ్మ వేణుగాన విలోలుడైన వెంకటేశునోద వీణ వాయించనే అలమేలు మంగమ్మ
अध्ययन संस्था जो तिरुपति Oh